चतुर्थस्कन्धनामानि विसर्गलीला विसर्गकर्ता सर्वेश कोटिसूर्यसमप्रभः अनन्तगुणगम्भीरो महापुरुषपूजितः अनन्तसुखदाता च ब्रह्मकोटिप्रजापतिः सुधाकोटिस्वास्थ्यहेतुः कामधुक्कोटिकामदः समुद्रकोटिगम्भीरस्तीर्थकोटिसमाह्वयः सुमेरुकोटिनिष्कम्पः कोटिब्रह्माण्डविग्रहः कोट्यश्वमेधपापघ्नो वायुकोटिमहाबलः कोटीन्दुजगदानन्दे शिवकोटिप्रसादकृत् सर्वसद्गुणमाहात्म्यः सर्वसद्गणभाजनम् मनवादिप्रेरको धर्मो यज्ञनारायणः परः आकुतेषु नुर्देवेन्द्रो रुचिजन्माभयप्रदः दक्षिणापतिरोजस्वी क्रियाशक्तिपरायणः दत्तात्रेयो योगपतिर्योगमार्गप्रवर्तकः अनसूयागर्भरत्नामृषि वंशविवर्धनः गुणत्रयविभागज्ञश्चतुर्वर्गविशारदः नारायणो धर्मस्वरूनुर्मूर्तिगुण्ययशस्करः सहस्रकवचच्छेदी तपः सारो नरप्रियः विश्वानन्दप्रदकर्म साक्षी भारतपूजितः अनन्तान्भूतमाहात्म्यो बदरिस्थानभूषणम् जितकामो जितक्रोधो जितसङ्गो जितेन्द्रियः उर्वशी प्रभवः स्वर्ग सुखदायी स्थितिप्रदः अमानी मानदो वोक्ता भगवच्छास्त्रबोधकः ब्रह्मादिवन्द्यो हंस श्रीर्मायावैभवकारणम् विविधानन्तसर्गात्मा विश्वपूरणतत्परः यज्ञजीवनहेतुश्च यज्ञस्वामिष्टबोधकः नानासिद्धान्तगम्यश्च सप्ततन्तुश्च सद्गुणः